ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टुज्यमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अत्र पाठे सर्वादौ तुमुलौ क्रियायां क्रियार्थायाम् इति सूत्रे तत्र मूलः पक्षे त्रिजादयः विकल्पेन प्रबाध्य न प्रवर्तन्ते इति युक्तिः उक्ता। तत्र युक्तिः प्रदर्शिता पुनः अणुलुक्तेः इति, अन्यथा पुनः अणुल्ग्रहणमत्र न क्रियेत इति तत्र उक्तम्। नाम अणुल्त्रिचो इति कालसामान्यकर्तृविहितः अणुल् क्रियार्थक्रियोपपदे विषये भवति इति पुनरिह अणुल्विधानात् तदितरत्रिजादयो न भवन्ति इति विज्ञायते, अन्यथा अणुल्ग्रहणं प्रकृते व्यर्थं खलु स्यात् इति व्याख्यायामपि अस्माभिः विस्तरेण विचारितम्। तदनन्तरम् अक्रियार्थोपपदार्थं तुमुनः विधानाय अग्रिमं सूत्रमस्माभिः पठितम्। समानकर्तृकेषु तुमुन् इति। इच्छार्थेषु एककर्तृकेषु उपपदेषु धातोः तुमुन् स्यात् इति अर्थः तत्र दृष्टः। इच्छति भोक्तुं किञ्च प्रकृते भोक्तुमिच्छति इत्यत्र भोजनविषयिणी इच्छा इति प्रतीयते, न तु भोजनार्था इच्छा इति एवं युक्त्या तत्र अस्माभिः ज्ञातं यत् क्रियार्थोपपदत्वं प्रकृते इषिक्रियायाः न भवति इति। इच्छति भोक्तुं, वष्टति भोक्तुं, वाञ्छति भोक्तुम् इत्यादीनि अन्यानि अपि रूपाणि अत्र अस्माभिः ज्ञातानि, अन्येपि प्रयोगाः ज्ञाताः। ततः अनन्तरं तुमुन् प्रत्ययविधायकं सूत्रम् अग्रे पठितं। शकदृशज्ञाग्लाघटरबलभः क्रमसहारः स्थिरतेषु तुमुन् इति। तत्र सूत्रे शकादयः ये पठिताः तेषु उपपदेषु सत्सु धातोः तुमुन् इति प्रत्ययः भवति। येषु उपपदेषु धातोः तुमुन् स्यात् इति मूले तत्र सूत्रार्थोऽपि उक्तः। ततः तत्र शक्नोति भोक्तुं, धृष्णोति भोक्तुं, जानाति भोक्तुं, ग्लायति भोक्तुं, घटते भोक्तुं, आरभते भोक्तुं, लभते भोक्तुं, क्रमते भोक्तुं, उत्सहते भोक्तुम्, अर्हति वा भोक्तुम् इति इमानि सर्वाणि अपि उदाहरणानि दृष्टानि। भुजधातुः अत्र एकः स्वीकृतः, अन्यं धातुमादाय अपि वयं रूपाणि अत्र वक्तुं निश्चयेन शक्नुमः एव। ततः तत्र उक्तं विशेषः उक्तः यत् अर्थग्रहणम् अस्ति नैव सम्बध्यते, अनन्तरत्वात् अस्ति भवति विद्यते वा भोक्तुम् इति प्रयोगाः तत्र दृष्टाः। तदनन्तरं सूत्रमस्माभिः पठितं पर्याप्तिवचनेष्वलमर्थेषु इति। पर्याप्तिः पूर्णता, तद्वाचिषु सामर्थ्यवचनेषु उपपदेषु तुमुन् स्यात् इति तत्र अर्थः दृष्टः। तत्र पर्याप्तो भोक्तुम् इति अग्रिमं नाम तत्र उदाहरणं पठितं। प्रवीणः कुशलः पटुः
इति अर्थः तत्र दृष्टः। तत्र दलकृत्यं दृष्टं, नाम पर्याप्तिवचनेषु किम् इति कुतः उच्यते अलं भुक्त्वा, अलमर्थेषु किम् इति कुतः उच्यते पर्याप्तं भुक्ते, प्रभूतता इह गम्यते न तु भोक्तुः सामर्थ्यं पर्याप्तं भुङ्क्ते इत्यत्र। अलं भुक्त्वा अत्र निषेधार्थः उच्यते, गम्यते न तु पर्याप्त्यर्थः इति सर्वम् अस्माभिः विचारितं। तदनन्तरं कालसमयवेलासु तुमुन् इति अग्रिमं सूत्रं पठितं। पर्यायोपादानार्थं पर्यायोपादानम् अर्थोपलक्षणार्थं, तत्र शब्दानां पर्यायेण पाठः अर्थस्य उपलक्षणभूतः भवति। सूत्रार्थः दृष्टः। कालार्थेषु उपपदेषु तुमुन् स्यात्, कालः समयः वेला अनेहः वा भोक्तुम् इति तत्र रूपाणि दृष्टानि। ततः उक्तं प्रैषादिग्रहणमिह अनुवर्तते तेनेह न भूतानि कालः पचति इति वार्ता इति। ततः अग्रे सूत्रं पठितं भाववचनाश्च। तत्र भाव इत्यधिकृत्य वक्ष्यमाणाः घञादयः क्रियार्थायां क्रियायां भविष्यति स्युः इति तत्र अर्थः दृष्टः। यागाय याति इति अत्र उदाहरणं दृष्टं। ततः तुमर्थात् इति चतुर्थी, सा चतुर्थी अस्माभिः कारकप्रकरणे विभक्त्यर्थप्रकरणे पठिता। तदनन्तरम् अस्माभिः अण्कर्मणि च इति सूत्रं पठितुमारब्धम्। तत्र कर्मण्युपपदे क्रियार्थायां क्रियायां च अण् स्यात् इति तत्र सूत्रस्य अर्थः पठितः। पठ्यमानश्च वर्तते, इदं सूत्रं पठ्यमानम् अस्माभिः वर्तते। एतावान् विचारः गते पाठे अस्माभिः पठितः। अयम् अस्मत्क्रमे तत्र द्वितीयः पाठः उत्तरकृदन्तप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उत्तरकृदन्तप्रकरणस्यास्य तत्र तृतीयः पाठः आरब्धः भवति। तत्र अग्रे पठामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तीः एकवारं पठामः पौर्वापर्यसम्बन्धार्थं। भाववचनाश्च क्रियार्थायां क्रियायाम् इति भविष्यति इति च अनुवर्तते। भावे च इत्येव सिद्धे वचनग्रहणस्य प्रयोजनमाह भावे इत्यधिकृत्येति। भावे इत्यधिकृत्य घञादयः विधास्यन्ते ये सामान्यतः ते क्रियार्थायां क्रियायाम् उपपदे भविष्यति काले विशेषविहितेनापि तुमुना समुचिताः भवन्ति इत्यर्थः। न च वासुरूपविधिना सिद्धमेतदिति शङ्क्यम्। तल्युट् तुमुनखलर्थेषु वासुरूपविधिर्नास्ति इत्युक्तेरिति भावः। ननु यागाय याति इत्यत्र यागस्य सम्प्रदानत्वाभावात् कथं चतुर्थी नापि तादर्थचतुर्थी तादर्थ्यस्य प्रत्ययेन एव लाभादिति इत्यत आह तुमर्थादिति अण्कर्मणि च चकारेण क्रियार्थायां क्रियायाम् इति समुच्चीयते। तदाह क्रियार्थायां क्रियायां चेति इति एतावत् पर्यन्तः च व्याख्याभागः पठितः। अधुना अग्रे वयं पश्यामः। अपि च अहं पुनः श्रोतॄणां भवताम् अवधानं व्याख्यातुः एतां पङ्क्तिं प्रति कारयितुम् इच्छामि। तत्र उक्तं खलु
भावे इत्यधिकृत्य ज्ञयादयः विधास्यन्ते ये सामान्यतः ते क्रियार्थायां क्रियायाम् उपपदे भविष्यति काले विशेषविहितेनापि तुमुना समुच्चिताः भवन्ति। विशेषेण विहितः तत्र तुमुन् अपि भवति, पक्षे एते अपि भवन्ति इति कथयन्नस्ति सः। अपि च वासरूपविधिना तु तन्न सिद्धं कुतः क्त ल्युट् तुमुन् इत्येतेषु अर्थेषु वासरूपविधिर्नास्ति इति परिभाषा पूर्वं चर्चिता वर्तते। अतः इदम् एकम् अवधानं वयम् अग्रे कुर्मः। अग्रे तर्हि सूत्रार्थः पठितः। कर्मण्युपपदे क्रियार्थायां क्रियायां च अण् स्यात् इति। व्याख्याता अग्रे किं कथयन्नस्ति इति पश्यामः। तथा च क्रियार्थायां क्रियायां कर्मणि च इति उपपदद्वये, नाम क्रियार्थायां क्रियायां कर्मणि च, यतः चकारग्रहणेन तत्र उपपदद्वयम् अत्र वर्तते, एवं खलु। सूत्रार्थे अपि स्पष्टतया ज्ञायमानम् अस्ति खलु। कर्मण्युपपदे क्रियार्थायां क्रियायां च, कर्मण्युपपदे इत्येकः विषयः, क्रियार्थायां क्रियायां च नाम क्रियारूपे उपपदे च इति भावः। तदेव व्याख्याता स्पष्टतया कथयन्नस्ति। क्रियार्थायां क्रियायां कर्मणि च इति उपपदद्वये सति एव अस्य प्रवृत्तिः। तर्हि युगपद्वयोः सत्ता अपेक्षिता वा इति उदाहरणे स्पष्टीभविष्यति, पश्यामः। न अन्यतरस्मिन् इति भाष्ये स्पष्टम्। तर्हि उपपदद्वयम् अत्र योपदपेक्षितमिति भाति, पश्यामः। कर्तृर्थको यमण् नाम अयम् अण् यः विधीयते सः कर्तृर्थकः भवति इति भावः। कर्तरि कृत् इत्यधिकारात् इति कथयति। अत्र णुल्तृचौ इति बाधित्वा कर्मण्यण् इति सामान्यविधिना अण् प्राप्तः इति वक्तव्यम्। अण् तत्र णकारः हल् भूतः। पुनः पठामः किं कथयति। अत्र णुल्तृचौ इति बाधित्वा कर्मण्यण् इति सामान्यविधिना अण् प्राप्तः, तं तावत् क्रियार्थायां क्रियायाम् उपपदे विशेषविहितः तुमुनुलौ इति णुलः बाधितुम् उद्युङ्क्ते। वस्तुतः णुल् बाधितुम् उद्युङ्क्ते इति वक्तव्यमिति भाति मम। नाम तं कं यः कर्मण्यनित्येन अण् प्राप्तः तं तावत् क्रियार्थायां क्रियायाम् उपपदे विशेषविहितः तुमुन्नुलौ इति णुल् बाधितुम् उद्युङ्क्ते। सम्यक् अग्रे कथयति। बाध्यबाधकभावं सर्वं ज्ञापयन्नस्ति, बोधयन्नस्ति। तत् सम्यक्तया एतं विषयं पठामः। तेनैव मूले अग्रे यः विचारः क्रियमाणः वर्तते सः स्पष्टः भविष्यति। कथयति। पुनर्णुल् विधिसामर्थ्येन, एवं खलु, वासरूपविधेः अत्र अप्रवृत्तेः उक्तत्वात्। वासरूपविधिरत्र न भवति। सम्यक्। तमिमं णुलं बाधितुम् अयम् अण् विधिः इत्युच्यते। तदाह णुलोपवाद इति मूले उक्तं खलु। णुलः अपवादः भवति, एषः अण् इति भावः। सम्यक्। तदेव कथयति। तुमुन्नुलौ इति विहितस्य णुलोपवादः इत्यर्थः। एवञ्च णुलाबाधितस्य कर्मण्यण् इति अयम् अण् विधिः प्रतिप्रसवार्थ इति स्थितम्, एवं खलु। तुमुन्नुलौ इत्यत्र णुलाबाधितः यः कर्मण्यण् इति अण्, तस्य प्रतिप्रसवार्थः अयं विधिः पुनः अत्र आरब्धः वर्तते इति भावः। अग्रे किमपि कथयति। ननु सन्ति अत्र केचन विचाराः। तर्हि तत्र
आदौ उदाहरणं साधयामः इति चिन्तयामि। यतः ततः अग्रिमपङ्क्तिमादाय विचारः क्रियमाणः अस्ति व्याख्यात्रा। अस्तु, पश्यामः। काण्डलावो व्रजति इत्यस्ति, एवं खलु? नाम काण्डस्य कर्तनं करिष्यति इति कृत्वा गमनं करोति, व्रजनं करोति इति भावः, इति उदाहरणस्य अर्थो भवति। तर्हि काण्डलावः काण्डं लुनाति इति व्रजति इति विग्रहः अत्र कर्तव्यः। काण्ड इति कर्मणि उपपदे सति लू धातोः अणप्रत्ययः अचुण्यणिति तेन वृद्धिः भवति। काण्डलौ आवादेशः भवति काण्डलाव काण्डलाव। तद् उपपदमतिङ् इति समासः प्रातिपदिकसंज्ञां सुब्लुक् इत्यादिकं कृत्वा सर्वान्ते तत्र विभक्तिकार्यं कृत्वा काण्डलावः इति रूपं सिद्धं भवति। सम्यक् इत्यस्ति विषयः। इति उदाहरणम्, एकमेव उदाहरणम् अत्र दत्तं वर्तते। अन्यानि अपि उदाहरणानि द्रष्टुं शक्यन्ते अथवा काशिकादिषु बोद्धुं शक्यन्ते। अधुना एतद् उदाहरणमेकम् अवगत्य संसाध्य व्याख्यानं प्रति आगच्छामः। साधितमेव इदानीं व्याख्यानं। मूले तत्र पङ्क्तिः अस्ति, परत्वादयं कादीन् बाधते कम्बलदायो व्रजति इति पङ्क्तिद्वयं यद् मूले दृश्यमानं वर्तते, तत् पङ्क्तिद्वयस्य अस्माभिः अधुना अवतरणिकात्वेन, नाम अपेक्षितविचारत्वेन, आधारभूतविचारत्वेन यद् उच्यमानं वर्तते तदधुना पश्यामः। कथयति, ननु अणुलास्थितस्य अणः प्रतिप्रसवे अपि, अणुलः प्रतिप्रसवः अणुलाबाधितस्य, क्षन्तव्यम्, अणुलाबाधितस्याणः नाम अणुल् बाधते, तुणुलुक्रियायां क्रियार्थायाम् इत्यत्र विद्यमानः अणुल् बाधते कर्मण्यणम्, एवं खलु? तस्यापि प्रतिप्रसवार्थम् अण्कर्मणि च इत्युच्यते। तद् कथयति, ननु अणुला बाधितस्य अणः प्रतिप्रसवे अपि आतोनुपसर्गे कः इति कप्रत्ययः कम्बलदायो व्रजति इत्यत्र दुर्निर्वारः। नाम कम्बलदायः इति न स्यात्, कम्बलदः व्रजति इति वक्तव्यं भवेत्। यतः कप्रत्यये सति कम्बलदः इति रूपं स्यात्। अणि तु कम्बलदायः इति भवति। अपेक्षितं तु रूपं कम्बलदायः इत्येव अस्ति, कम्बलदः इति नास्ति। सम्यक् कथयति, कप्रत्ययः कम्बलदायो व्रजति इत्यत्र दुर्निर्वारः। कुतः कथयति, कप्रत्ययस्य कर्मण्यपवादत्वात्, नाम कर्मण्यणपवादत्वात्, नाम कर्मण्यण् इत्यनेन यः अण् विधीयते तस्य अपवादः सः कः, आतश्चोपसर्गेति कप्रत्ययः। अपवादत्वात् सरूपत्वेन च वासरूपविध्यप्रवृत्तेः वासरूपविधेः प्रवृत्तिः न भवति इति कृत्वा, अतः कप्रत्ययः स्यात् खलु, प्रबाध्य स्यात् खलु। कथयति, न चायं वैशेषिकः अणविधिः कप्रत्ययस्याप्यपवाद इति शङ्क्यम्। वैशेषिको नाम विशेषेण विहितः अणविधिः यः अणकर्मणि च इति, कप्रत्ययस्य अपवादः इति शङ्क्यं। नाम अपवादः नास्ति। कुतः, न ह्ययम् अपूर्वः अणुविधिः, किन्तु लाघवात् कर्मण्यण् इत्यत्र इति अण एव इति अण एव अत्र प्रतिप्रसूयते, अतः अपूर्वः विधिः अयम् इति तु नास्ति। स च कर्मण्यण् इत्यण् सामान्यविहितः आतोनुपसर्गे कः इति वैशेषिकस्य नापवादः, प्रत्युत कप्रत्ययः एव तदपवादः। अतः कम्बलदायो व्रजति इत्यत्र कर्मण्यपवादं तुमुन्नूलौ इति नूलं बाधित्वा कप्रत्ययः स्यादित्यत आह परत्वादयं कादीन् बाधते इति। मूले पश्यन्तु,
परत्वादयङ्कादीन् बाधते। नाम आतश्चोपसर्गे इति कादयः ये पूर्वं विहिताः वर्तन्ते, ततः परतः अष्टाध्याय्याम् इदं सूत्रं भवति। अतः परत्वात् तान् प्रबाध्य प्रवर्तते इति भावः। तेन किं? तेन कम्बलदायो व्रजति इति सिद्ध्यति खलु। न कम्बलं दास्यति इति कृत्वा व्रजनं करोति इति भावः। अतः कम्बल इति कर्मण्युपपदे दा धातोः अणि सति एव कम्बलदायः, कम्बलदा अण् आतो युक्तण् कृतोः इति अणि सति एव तत्र युगागमः भवति। कप् प्रत्यये परतः तु युगागमः न भवति। कम्बलदायः व्रजति इति सिद्ध्यति। एवं खलु। अग्रे कथयति व्याख्याता, आदिना सामगो गुरुकुलं व्रजति इत्यादौ गापोष्टगित्यादि संग्रहः इति। सामगः गुरुकुलं व्रजति अण्कर्मणि च इति आवर्तते। अस्तु, तद् पठिष्यामः। नाम आदिशब्देन, नाम मूले उक्तं खलु कादीन् बाधते, तत्र आदि इति शब्दद्वारा गापोष्टक इत्यादयः ग्राह्याः। सामगः तानपि प्रबाध्य अण्कर्मणि च इति प्रवर्तते इति भावः इति उच्यमानं वर्तते। अण्कर्मणि च अग्रे कथ्यते, अण्कर्मणि च इति हि आवर्तते, नाम तस्य आवर्तनं भवति। प्रतिप्रसवविधिः अपूर्वविधिश्च। प्रतिप्रसवविधिः यः वर्तते सः अपूर्वविधिः वर्तते। कथयति, तत्र प्रतिप्रसवविधिना णुला अणः बाधनिवृत्तिः। एवं खलु। प्रतिप्रसवविधिना णुला अणः णुला अणः बाधः न भवति, अणः प्रवर्तते इति भावः। अपूर्वविधिविहितस्य तु अणः तृतीयपादीयस्य द्वितीयपादस्थप्रत्ययापेक्षया परत्वात् कादिप्रत्ययाः अणा अनेन बाध्यन्ते इत्यर्थः। एतच्च भाष्ये स्पष्टम्। इतौ ऊर्ध्वं दृट् शेषे च इत्यादि सूत्रेषु क्रियार्थायां क्रियायाम् इति निवृत्तं अष्टाध्याय्यां भविष्यति इत्येव अनुवर्तते इति बोध्यं। भविष्यति इत्येतस्य एव अनुवर्तनम् इतः परमग्रे भवति इति उच्यते। अस्तु, तदेव भाष्यस्थः अपि कश्चन विचारः अत्र उपस्थापितः। परन्तु एतावान् विषयः यदि अत्र सम्यक्तया अवगतः तर्हि भाष्ये अवगमनाय काचित् सरलता भवति। एवं तर्हि नाम क्रियायां क्रियार्थायाम् इत्येतस्य अर्थस्य अत्र निवृत्तिः भवति इत्युक्तं। भविष्यति इति इतः अग्रे सम्बध्यते इति च उक्तम्। अतः अधुना तद् मनसि कृत्य अग्रे पठिष्यामः। तन्मूले अपि कथयिष्यति भविष्यतीति निवृत्तं, परन्तु व्याख्यातरा किमुक्तं, भविष्यति इत्येव अनुवर्तते। अपि च अण्कर्मणि च इति तृतीयाध्यायस्य तृतीयपादस्य 12 सूत्रम् अग्रिमं तु अस्माभिः अस्यैव पादस्य 16 सूत्रं पठ्यमानं वर्तते। एवं किल। तत्र वस्तुतः इदं सत्यमपि अस्ति। यतः अष्टाध्याय्याम् इतः अग्रे सूत्रं पश्यामश्चेत् लृट् शेषे च लृटः सद्वा अनद्यतने लुटु एते सर्वेपि तत्र भविष्यति एव विधानं कुर्वन्ति खलु। ततः अग्रिमं सूत्रम् अस्माभिः इदानीं पठनीयं वर्तते। सम्यक् व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। पदरुज मूले पश्यामश्चेत् पदरुजविषस्पृशो घञ् इति वर्तते सूत्रं। तत्र पदरुजविदस्पृशः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। घञ् इति प्रथमान्तं भवति। सम्यक्। प्रकृते
तदेव इदानीं भावे भवन्ति इति यत्पूर्वम् अधिकारः कृतः आसीत् खलु, सः अधिकारः एवम् 11 सूत्रं खलु, तस्यापि अर्थसम्बन्धः अत्र स्यादेव। पश्यामः। धातोः प्रत्ययः परश्च इत्यादिकं सर्वम् अनुवर्तते। ततः किं कथयति व्याख्याता इति चेत् कर्तरीत्येव। ओह, तथा वा? तत्र मूले उक्तं भविष्यति इति निवृत्तं। सम्यक्। वा न वा? विद्यते असौ पादः, क्षन्तव्यं, पद्यते असौ पादः। व्याख्याता कथयति कर्णस्याप्यत्र विवक्षातः कर्तृत्वं। पादः कर्णभूतः भवति, परन्तु विवक्षातः तस्य कर्तृत्वं स्वीक्रियते, अतः पद्यते। एवं खलु, नाम गच्छति, गमनं करोति इति। सः पादः कर्तृत्वविवक्षया तथा भवति। विवक्षातः कारकाणि भवन्ति इति न्यायेन। तर्हि पदधातौ घञ् अत उपधायाः इत्यनेन वृद्धिः भवति। अतः तत्र पाद पाद इति पदगतौ इति धातुः खलु, अतः तस्मात्। रुजतीति रोगः। व्याख्याता किं कथयन् अस्ति? एरच् इत्यतः प्राग् घञधिः क्रियते। ओह, तथा। तर्हि अत्र पादरुजविषस्पृशो घञ् स्त्रीस्थिरे भावे कर्तृजकारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इङश्च उपसर्गे रुवः। ततः अग्रे संज्ञे परौ रश्मौ च एरच्। तृतीयाध्यायस्य तृतीयपादस्य 55 सूत्रं भवति एरच्। अतः ततः पूर्वं घञः अधिकारो भवति, नाम पदरुजस्पृशो घञ् इत्यतः तत् अग्रे अनुवर्तते इति भावः। अपि च एतावता तर्हि किं नाम एकः विशेषः अत्र मया चर्चयितुम् इष्यते। भाववचनाश्च इति भावे इति अधिकृत्य वक्ष्यमाणाः घञादयः स्युः, एवं खलु। परन्तु प्रकृते तत्र भावे इति अधिकृत्य, एवं भावे इति तु इतोपि पठनीयमस्ति अग्रे, इतोपि नागतमस्ति। अयं यः घञ् वर्तते सः घञ् तु कर्तृर्थे अस्ति इति व्याख्यात्रा उद्घोषितम्। अस्तु, उदाहरणान्तरं पश्यामः। रुजतीति रोगः, कर्तरि घञ्। रुजधातुः द्वितीयः अस्ति खलु, अतः तत्र रुज घञ् लघूपद पुगन्तलघूपदस्य चैतन्येन लघूपदः गुणः भवति। रोज घञः अवशिष्यते। चजोः कुघ्ण्यतोः इत्यनेन जकारस्य कुत्वेन गकारः भवति। रोगः इति सिद्ध्यति। एवं खलु। ततः पदरुज स्पृश इति अस्ति खलु, स्पर्शः। स्पृशति इति स्पर्शः, नाम यः स्पर्शं करोति, कर्तरि एव अत्रापि घञ्। स्पृशसंस्पर्शनेति धातोः घञ् भवति। पुगन्तलघूपदस्य चैतन्येन गुणः भवति। सचरपरस्सन् प्रवर्तते। स्पर्श स्पर्श विभक्तिकार्ये कृते स्पर्शः इति सिद्ध्यति। एवं खलु। ततः अग्रे पश्यामः। अस्मिन् सूत्रे तावानेव विशेषः। अग्रिमं सूत्रम् अधुना पश्यामः। तत्र सूत्रमग्रे पठनीयमस्ति, परन्तु ततः पूर्वम् एतावता अस्माभिः किं किं पठितम् इति मध्ये मध्ये बुद्धौ तेषां विषयाणाम् अपि उपस्थितिः भवेत्। नाम सामान्येन उणादयः बहुलं प्रवर्तन्ते इत्युक्तं, पुनः तुमुन् अपि च णुल् इति पठितः। तुमुनः केचन विधयः पठिताः, सूत्राणि पठितानि क्रियार्थोपपदे अक्रियार्थोपपदे च। पुनः भाववचनाश्च इति अधिकारः पठितः। अण्कर्मणि च इति
कर्मण्यनित्येतस्य प्रतिप्रसवः च एतावता पठितः वर्तते। इदानीं घञः प्रपञ्चे वयं प्रविष्टाः स्मः। समीचीनम्। अस्तु, अग्रे सूत्रं भवति सृस्थिरे इति। तत्र सृ इति प्रथमं पदं भवति। एतत् पदस्य विषये कथयति। सृ इति लुप्तविभक्तिकं, मूले उक्तं खलु, लुप्तपञ्चमीकम् इत्यर्थः इति व्याख्याता कथयति। नाम पञ्चमी नाम विभक्तीकम् इति उक्तं खलु, लुप्तविभक्तिकम् इत्युक्तं खलु। तर्हि का विभक्तिः अत्र लुप्ता स्यात् इति चेत् तत्र पञ्चमी विभक्तिः लुप्ता भवति इति। सुपां स्वरूपोरुसवर्णाच्छेयाडाड्यायाजालः इत्यादिकं सर्वम् अस्माभिः पठ्यते खलु। छन्दोवत् सूत्राणि भवति इति न्यायेन। नाम नायं नूतनः विषयः अस्माकं कृते असकृतश्रुतः वर्तते भवतु नाम। अग्रे सृस्थिरे इत्यत्र पादारुजविषस्पृशो घञ् इत्यतः घञ् इत्यनुवर्तते। एरच् इत्यतः पूर्वं घञ् अस्ति इत्युक्तं खलु, अतः तत् स्मर्तव्यम्। सूत्रार्थं पश्यामः। व्याख्याता कथयति स्थिरे कर्तरि इति। मूले पश्यन्तु, स्थिरे कर्तरि सर्तेः घञ् स्यात् इति। स्थिरे इत्युक्तं, तस्य उदाहरणे इतोपि स्पष्टता भविष्यति। कथयति स्थिरे इति कर्तृविशेषणं, न तु उपपदमिति भावः। सम्यक् एवमस्ति। तत्र सर्तेरिति कथयति भ्वादेर्जुहोत्यादेश्च ग्रहणं प्रकृते भवति, न तु जुहोत्यादेः एव व्याख्यानात्। भ्वादिस्थोऽपि अत्र गृह्यते, जुहोत्यादिस्थः अपि अत्र सृधातुः गृह्यते इति भावः। तदाह सरति कालान्तरमिति सारः इति। अर्धर्चादिपाठात् पुंस्त्वं क्लीबत्वं च, अतएव स्थिरिति नोपपदं। स्थिरमिति उपपदं नास्ति। कर्तरि इति तस्य विशेषणमिदं भवति इति भावः। तर्हि अयमपि कर्तरि घञ् वर्तते। सम्यक्। अतः घञ् सर्वदापि भावे एव भवति इति नास्ति। कर्तरि पश्यन्तु, पठन्तः स्मः वयं। सरति कालान्तरमिति सारः उच्यमानं वर्तते। तर्हि नाम यः कस्मिंश्चित् एकस्मिन् काले विद्यमानः अपरं कालं यावत् चिरस्थायिरूपेण अथवा स्थिरतया यः चलति सः सारः इत्युच्यते। एवं खलु इति तत्र विद्यमानस्य अस्य उदाहरणं भवति। तत्र काशिकायां यदि उदाहरणानि पश्यामः तर्हि तत्र तु चन्दनसारः उपपदमपि तत्र गृहीतं वर्तते। चन्दनस्य सारः चन्दनसारः न तथा न, षष्ठीसमासः खदिरसारः एवं रीत्या अपि तत्र उदाहरणानि प्रदत्तानि वर्तन्ते इत्यस्ति। दलकृत्यम् अपि काशिकायाम् अस्माभिः द्रष्टुं शक्यते। तत्र उक्तं स्थिरे इति किं सर्ता सारकः। अस्तु, अत्रापि कदाचित् दलकृत्यम् उच्येत, परन्तु सद्यः अत्र वार्तिकम् उच्यमानं वर्तते। तेन इतोपि स्पष्टी भविष्यति। नाम सारशब्दस्य अर्थः इतोपि स्फुटः भविष्यति। तत्र व्याख्याता वार्तिकं प्रति इङ्गितं करोति। अपि च सार इति शब्दः स्पष्टः खलु, नाम तस्य रूपसिद्धिः स्पष्टा किल। नाम सृघञ् घञ् अस्ति, अतः अचोण्यणिति इत्यनेन तत्र वृद्धिः जायते। सार
अ नाम उर्ण्डकरः इत्येतस्य प्रवृत्त्या सार असार विभक्तिकार्ये कृते सारः इति सिद्ध्यति। ततः व्याधीति वार्तिकमस्ति, मूले पश्यामः। व्याधिमत्स्यबलेषु चेति वाच्यम् इति। तर्हि नाम साधितस्य उदाहरणस्य अर्थस्य निर्णयार्थमिदं वार्तिकं न, परन्तु भिन्नः कश्चन विषयः वर्तते। व्याख्याता कथयति वार्तिकम् अस्थिरार्थम् एवं खलु। तर्हि वार्तिकस्य अर्थः कः ज्ञेयः इति चेत् व्याधिः मत्स्यः बलम्, येषु अर्थेषु अपि स्त्रीधातोः घञ् इति प्रत्ययः भवति इति भावः। एवं खलु। अतिसारो व्याधिः इत्युच्यते खलु। नाम शरीरात् शौचक्रिया एव जायमाना भवति, समग्रं जलं बहिः गच्छति, अशक्तिर्जायते, तादृशव्याधिविशेषः अयम् अतिसारः इति। तत्र अतिपूर्वकात् सृधातोः घञ् सति इदं सिद्ध्यति। एवं खलु। कथयति उपसर्गस्य इति दीर्घः क्व अतीसारः इत्यत्र। तत्र उपसर्गस्य गण्यमनुष्ये बहुलं, तेन उपसर्गे विद्यमानस्य इकारस्य दीर्घः भवति अतीसारः इति सिद्ध्यति। अपि च कथयति अन्तर्भावितण्यर्थोऽत्र सरतिः महति सारयति, महतीं गतिं कारयति, उदरस्य प्राणिनः पुनः पुनः शौचालयं प्रति गन्तुं वा एवं खलु। तादृशः एषः व्याधिः अतिसारः व्याधिः भवति इति। तदेव कथयति रुधिरादिकम् अतिशयेन सारयति इत्यर्थः। कदाचित् तत्र रुधिरमपि प्रवहति गुदद्वारेण, तादृशः अयं रोगविशेषः भवति इति भावः। एवं खलु। ततः मत्स्यार्थे विसारो मत्स्यः, तत्र विउपसर्गपूर्वकात् सृधातोः घञ् सति विसारः इति सिद्ध्यति। सम्यक्। सारो बल इति कथयति व्याख्याता। तत्र मूले सारो बले दृढांशे च, बलार्थः तृतीयः उक्तः खलु सूत्रे, अतः तद्विषये कथयन् अस्ति। सारो बले दृढांशे च व्याख्याता कथयति सारो बल इति। भाष्ये तु खदिरसार इत्युदाहृतम्। एवम् अत एव काशिकायां तथा उदाहरणं दृश्यते। तथा अस्तु। ततः एतत् सूत्रगतः एतावानेव विशेषः अत्र सम्पन्नः अभूत्। अधुना वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं सूत्रं भवति भावे इति। तत्र भावे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। सम्यक्। पादारुजविषस्पृशो घञित्यतः घञित्यनो वर्तते। अत्र भाववचनाश्च इत्यपि स्मर्तव्यमिति स्मरामि इति भावयामि। किमुक्तं भावे इत्यधिकृत्य वक्ष्यमाणाः घञादयः क्रियार्थायां क्रियायां भविष्यति स्युः इति। एवं खलु। परन्तु इतः अग्रे भविष्यति इत्येव अनुवर्तते, क्रियार्थायां क्रियायाम् इति तु न अनुवर्तते इत्यपि उक्तं खलु। आम्, क्रियार्थायां क्रियायाम् इत्येतस्य अपेक्षा अण्कर्मणि च इत्यादिषु आसीत्। इदानीं तद् निवृत्तं भविष्यति इत्येव अस्ति। नैव, भविष्यति इत्यपि निवृत्तं खलु। भविष्यति इति निवृत्तम् इति पदरुजविषस्पृशो घञ् इत्यत्र उक्तं खलु, तस्यापि निवृत्तिः जाता वर्तते। सम्यक्। अतः भाववचनाश्च इत्येतस्य प्रभावः
एतावत्सु एव सूत्रेषु आसीत् वा इति भाति, नाम सृस्थिरे एतावत् पर्यन्तमेव। अस्तु, अग्रे किमपि भविष्यति यदि पश्यामः। तर्हि सद्यः तस्य स्मरणं नापेक्षितं वा इति भाति। भवतु, पश्यामः अग्रे। यतः भविष्यतीत्यपि निवृत्तं, क्रियायाम् इत्यपि निवृत्तम् इति उभयं निवृत्तं चेत् तर्हि भाववचनाश्च इत्येतस्य अधुना अग्रे सम्बन्धः नास्ति इति भाति सद्यः। विशेषः कश्चन अग्रे आगमिष्यति चेत् पश्यामः। अस्तु, अग्रे सूत्रं भवति भावे सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति भाव इत्येतस्य। भावशब्दस्य रूपसिद्धिः अपि कदाचित् अनेनैव सूत्रेण भवेत्। पश्यामः। व्याख्याता आदौ कथयति को नाम भावः इति। नाम सूत्रार्थात् पूर्वं कञ्चन विशेषं कथयन्नस्ति व्याख्याता। सः विशेषः अस्माभिः श्रोतव्यः। आम्, कथयति भावो भावना क्रिया। भावो अर्थात् भावना अर्थात् क्रिया अथवा व्यापारः इत्यपि वक्तुं शक्नुमः। अस्तु, सा च धातुत्वेन सकलधातुवाच्या इत्यादि मूलव्याख्यावसरे सर्वधातुवाच्यं क्रियासामान्यं तद्विशेषः पाकादिश्च धातुविशेषवाच्यः तत्र क्रियासामान्यं भावशब्दार्थः तिङ्वाच्यं लिङ्गसङ्ख्यान्वय अयोग्यं साध्यावस्थापन्नं कृतवाच्यं तु लिङ्गसङ्ख्यान्वययोग्यं सिद्धावस्थापन्नं कृत अभिहितः भावः द्रव्यवत् प्रकाशते इति भाष्यादिति प्रपञ्चितम्। एवं खलु। तत्र मूले इति कथयति, नाम मूले एवं पङ्क्तिम् आरब्धवान् खलु। न वा? सा तु धातुत्वेन सकलधातुवाच्य इत्यादि मूलव्याख्यावसरे, अत्र मूलव्याख्यावसरे अपि च भाष्ये च एवमेवं व्याख्यातं वर्तते। नाम अत्र विद्यमानस्य सर्वस्यापि विवरणस्य अभिप्रायः एषः एव, नाम काचित् क्रिया तत्र भावपदार्थेन बोध्या। नाम भावः नाम काचित् क्रिया इति मूलव्याख्यात्र तदुक्तं। नाम सा च धातुत्वेन सकलधातुवाच्य इत्यादि मूलव्याख्यात्रे अपि च सर्वं धातुवाच्यं क्रियासामान्यं तद्विशेषः पाकादिश्च धातुविशेषवाच्यः। तत्र क्रियासामान्यं भावशब्दार्थः भवति। तिङ्वाच्यं नाम तिङ्वाच्यं लिङ्गसङ्ख्यान्वययोग्यं साध्यावस्थापन्नं। तिङा यः सः भावः वाच्यते तत्र लिङ्गसङ्ख्यान्वय अयोग्यम् इति उच्यमानं वर्तते। नाम तिङ्वाच्यं लिङ्गसङ्ख्यान्वय अयोग्यं साध्यावस्थापन्नं तद् भवति। कृतवाच्यं च नाम कृतवाच्यं तु लिङ्गसङ्ख्यान्वय योग्यं सिद्धावस्थापन्नं च भवति। नाम तत्र लिङ्गसङ्ख्यान्वयस्य योग्यता न भवति यदि तिङ्वाच्यत्वम् अस्य भावस्य भवति, नाम क्रियायाः भवति। कृतवाच्यत्वे सति तु तत्र सङ्ख्यान्वययोग्यत्वं सर्वं भवति, नाम क्रियायाः कस्याश्चित् इति भावः। कृतविहितः भावः द्रव्यवत् प्रकाशते इति भाष्यादिति प्रपञ्चितं। नाम द्रव्यवत् प्रकाशते, नाम तत्र द्रव्यं नाम तदेव लिङ्गसङ्ख्याकारकादीनां सत्त्वं भवति इति भावः। चादयो सत्त्वे द्रव्यार्थाश्चादयः इत्यत्र द्रव्यशब्दः अस्माभिः ज्ञायते खलु। अतः भाष्यस्यापि अभिप्रायः अत्र अवगन्तुं शक्यः। अस्तु, नाम तत्र
काचित् क्रिया भावः इत्युच्यते इति सरलतया ज्ञातुं शक्यते। कथयति तदाह सिद्धावस्थापन्न इत्यादिना मूले पश्यन्तु। सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोर्घञ् स्यात्। नाम सिद्धावस्थापन्न सिद्धावस्था रूपेण धातोः अर्थः व्यापारभूतः क्रियाभूतः यः भवति तस्मिन् वाच्ये, नाम तस्मिन्नेव वाच्ये स एव यदा विवक्षितः भवति तदा धातोः घञ् इति प्रत्ययः भवति। नाम केवला क्रिया तत्र बुध्यते, नान्यत् किमपि। एवं खलु? तत्र कृदन्तत्वेन यदि सा क्रिया अस्माभिः उच्यमाना वर्तते तर्हि तत्र लिङ्गसङ्ख्यादिकं भवति। यदि तिङन्तत्वेन उच्यमाना वर्तते तदा तत्र लिङ्गादिकं न भवति इति भावः इत्यस्ति। तर्हि घञ् इति कुतः अनुवर्तते? कथयति पदरुज इत्यतस्तदनुवृत्तेरिति भावः। पदरुजस्पृशो घञ्, पदरुजविषस्पृशो घञ् इत्यतः तदनुवर्तते इति भावः। पदरुजविषस्पृशो इत्यत्र एकम् उदाहरणम् अहं त्यक्तवान्, विशति इति वेषः। अस्तु, तदेव विषधातुरपि अस्ति खलु, अतः तदपि अवगच्छन्तु। मया प्रमादात् तत् त्यक्तं। प्रायः तत्र व्याख्यायान्नासीत् वा इति कृत्वा त्यक्तवान् इति मम भाति। सत्यं व्याख्यायाम् इदम् उदाहरणं न चर्चितमिति कृत्वा। अस्तु, भवतु नाम। उदाह्रियते पाकः पाकौ इति। तर्हि पच धातोः घञ् प्रत्ययः भवति। तत्र अत उपधायाः इत्यनेन उपधावृत्तिः भवति। चोः कुघ्ण्यतोः इत्यनेन चकारस्य कुत्वेन ककारः भवति। पाक अपाक कोऽर्थः? पचनं तावदेव, पाकक्रिया तावदेव, अन्यत् किमपि न। एवं खलु? अत्र पाकः पाकौ पाकाः एवं रीत्या द्वित्वं वा बहुत्वं वा भवितुम् अर्हति। सम्यक्। अग्रे व्याख्याताग्रिमं सूत्रविषये तु किमपि न कथयन्नस्ति। तत्र तत् सूत्रान्तरं किमपि स्मरन्नस्ति। भवतु नाम। वयम् आदौ सूत्रस्य आरम्भं कुर्वन्तः तावत्पर्यन्तं प्राप्नुमः। अग्रे तत्र भावे इति सूत्रम् यदि पश्यामः, एवम् 18 सूत्रं भवति। अधुना एषः किञ्चित् घञ्सम्बद्धं कार्यं पुरस्कृत्य षष्ठाध्यायं प्रविशति। कः? ग्रन्थकारः। तत्र सूत्रं वर्तते स्फुरति स्फुलत्योर्घञ् इति। घञ्सम्बद्धानि अपि कार्याणि इदानीं मध्ये मध्ये वदिष्यति। षष्ठं सूत्रं षष्ठाध्यायस्य प्रथमपादस्य 47 इदं सूत्रं भवति। तत्र स्फुरति स्फुलत्योः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। घञ् इति सप्तम्यन्तं भवति। स्फुरतिश्च स्फुलतिश्च एवं स्फुरति स्फुलति तयोः स्फुरति स्फुलत्योः एवं खलु। ततः तत्र आदेच उपदेशेषिति इत्यतः आत एचः इति च अनुवर्तते। सम्यक्। सूत्रार्थः द्रष्टव्यः। मूले कथयति खलु अनयोः एचः आत्वं स्यात् घञ्। सम्यक्। तर्हि तत्र स्फुरणे इति धातोः घञ् प्रत्ययः भवति। स्फुर
उपधः वृद्धिः अत उपधायाः नैव आत्वं भवति खलु उपधः नाम आदौ सत्यम् आदौ तत्र पुगन्तलघुपधस्य चैतन्येन गुणः उपधः वृद्धेः प्रसङ्गः नास्ति यथा अकारः एव नास्ति उपधः भूतः इक् अस्ति अतः पुगन्तलघुपधस्य चैतन्येन गुणः भवति स्फोर अ प्रकृतसूत्रेण आत्वं स्फार स्फारः कोऽर्थः स्फुरणम् इति अर्थः तावत् स्फुलसञ्चलने इति अस्ति तत्रापि एवमेव स्फुल स्फोल आत्वं स्फाल स्फालः विभक्तिकार्ये कृते स्फालः इति सिद्ध्यति परि उपसर्गपूर्वकात् हृधातोः परीहारः इति उच्यमानं वर्तते तत्र कथयति मूले किम् उपसर्गे घञ् नाम पूर्वं सूत्रं पठितमस्ति अस्माभिः उपसर्गे घञ्यमनुष्ये बहुलम् इति दीर्घः परीहारः इति नाम समाधानम् एवं खलु तत्र काशे उपपदे सति इगन्तस्य एव प्रादेः दीर्घः स्यात् इति अर्थोपेतं सूत्रम् अस्माभिः इकः काशे इत्यत्र पठितं पूर्वं पठितमस्ति स्मार्यमाणं वर्तते इकः काशे कथयति काशे उत्तरपदे मूले पश्यन्तु पुनः एकवारम् इगन्तस्य एव प्रादेः दीर्घः भवति नान्यस्य एवं खलु तत्र उपसर्गस्य घञ्यमनुष्ये बहुलम् इत्यनेन प्राप्तं चेदपि तत्र काशे परतः इगन्तः यदि कोऽपि उपसर्गः वर्तते तस्यैव दीर्घः भवति अन्यस्य तु न भवति इति भावः तर्हि नीपूर्वकात् काश्रदीप्तौ इति धातुः वर्तते खलु काशधातोः घञ् सति नी इति इगन्तः वर्तते अतः दीर्घः भवति नीकाशः इति उदाहरणं सिद्धं भवति अनुपूर्वकात् कषधातोः घञ् सति अनूकाशः इति भवति तत्र इकः किं प्रकाशः प्र इति उपसर्गे सति प्र इति उपसर्गः तत्र इगन्तः नास्ति अतः इकः काशे इति नियमात् उपसर्गे घञ्यमनुष्ये बहुलम् उपसर्गस्य घञ्यमनुष्ये बहुलम् इत्यनेनापि प्रकृते दीर्घः न भवति अन्यथा प्राकाशः इति अनिष्टं रूपं भवति स्म इति भावः एवं खलु ततः व्याख्यातापि किं कथयन्नस्ति तत् पश्यामः इकः काशे इत्यत्र उक्तं खलु काशे उत्तरपदे तत्र कथयन्नस्ति उत्तरपदे इति अलु उत्तरपदे इत्यतस्तदनुवृत्तेरिति भावः तत्सर्वं पूर्वं पठितं ढलोपि पूर्वस्य इत्यतः दीर्घ इत्यनुवर्तते उपसर्गस्य घञ्मनुष्यम् इत्यतः घञीति तेनैव सिद्धे नियमार्थमिदं तदाह इगन्तस्यैवेति दीर्घस्यादिति घञी इति शेषः एवं खलु अस्तु अग्रे तत्र कथयति आचाम इति मूले उक्तं खलु आचमादेस्तु आचामः इति एवं खलु तत्र नोदात्तोपदेशस्य मान्तस्यानाचमेः इति सूत्रं पठितं खलु इति न वृद्धिः इति कथयति आचाम इति पश्चात् पश्यामः आदौ नोदात्तोपदेशस्य मान्तस्य अनाचमेः इति पठितं तर्हि तत्र शं घञ् इत्यवस्थायां मान्तत्वं वर्तते शं धातोः अस्य अत उपधायाः इत्यनेन प्राप्ता या वृद्धिः सा वृद्धिः प्रतिषिध्यते निषेधः भवति अतः शमः इत्येव भवति शम उपशमे इत्यस्मात् घञन्तः अयं प्रयोगः शमः तावदेव सम्यक् आचमादेस्तु आचामः तत्र निषेधः उक्तः खलु अनाचमेः इति आचमादिः यः घञ् वर्तते तत्र तु वृद्धिः भवत्येव
तदिदं सूत्रं पूर्वं सम्यक् पठितं वर्तते। व्याख्याता कथयति अनाचमेः इति पर्युदासान् न वृद्धिनिषेध इति भावः। नाम वृद्धिः तत्र भवत्येव अतोपधायाः इत्यनेन घञ् परतः, अतः आचामः इति च सिद्ध्यति। आचमनक्रिया इति भावः आचामः। सम्यक्। ततः कथयति कामः वामः विश्रामः इति तु अपाणिनीयम् इति कथयति। कं धातोः घञ् सति कामः इति अतो उपधायाः इति वृद्धिं कृत्वा साधयन्ति खलु, न युज्यते। वामः इति च साधयन्ति खलु, तदपि न युज्यते। यतः तत्र नो धातोपदेशस्य मान्तस्य अनाचमेः इत्यनेन वृद्धिनिषेधः खलु स्यात्। तथा वा? क्षन्तव्य तथा नास्ति। कामः वामः एतत्तु सम्यक्। विश्राम इति तु अपाणिनीयं। विश्राम इत्यत्र विषये उच्यमानमस्ति, नाम तद् अपाणिनीयं भवति इति भावः। अस्तु, कामः वामः तु सिद्ध्यत्येव। तत्र तु तर्हि कामः वामः इत्यत्र कं धातुः वं धातुः तत्र किं नो धातोपदेशस्य मान्तस्य नाचमेः इत्यनेन प्राप्यमाणः यः निषेधः सः न प्रवर्तते वा इति तद्विषये व्याख्यात्रा न किमपि उक्तं। नाम कामवाम इत्यनयोः विषयेन उक्तमिति भावः। आम्, तर्हि तत्र तदेव तत्रैव अस्ति समाधानं। न उदात्तोपदेशस्य, नाम कं धातोः वं धातोः वा उदात्तोपदेशत्वं नास्ति इति कृत्वा वृद्धेः निषेधोऽपि न प्रवर्तते, वृद्धिः भवत्येव इति भावः। केच उदात्ताः केच अनुदात्ताः तत्सर्वम् अस्माभिः पूर्वं शब्दाधिकारे सुष्ठु पठितं वर्तते। विश्राम इति विषये कथयति। विश्राम इति त्वपाणिनीयं विपूर्वकात् शं धातोः घञ् कथयति। नो धातोपदेशस्य इति वृद्धिनिषेधादिति भावः खलु इति अस्ति। तथापि तत्र वाङ्मये प्रसिद्धः प्रयोगः विश्रामः इति दृश्यते। तत्र शिष्टप्रयोगं लक्ष्यीकृत्य वा कथञ्चित् सिद्धिः अत्र द्रष्टव्या स्यात्, अथवा प्रकारान्तरेण वा अत्र प्रवृत्तिः कर्तव्या स्यात् इति मम भाति। अस्तु, पाणिनेः मते तु विश्रमः इत्येव वक्तव्यम् इति भावः। अस्तु, तर्हि एतावान् विशेषः अत्र अस्माभिः पठितः। नाम घञ् सम्बद्धः, घञ् प्रत्ययेन सम्बद्धः विशेषः पठितः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति अकर्तरि। मूले सूत्रं पश्यामश्चेत् अकर्तरि चकारके संज्ञायाम् इति। एतावता घञ् पठितः, सः भावे घञ् पठितः। भावशब्दः अपि भूत् धातोः घञ् प्रत्यये सति भाव इति, नाम वृद्धिः जायते, ततः आवादेशे सति भाव इति सिद्ध्यति। भवतु नाम भावः नाम सत्ता, तावदेव इत्येव अर्थः। क्रिया, प्रकृते भावशब्दस्य तु तद् क्रिया इति अर्थः, व्यापारः इति अर्थः दृष्टः। अकर्तरि च कारके संज्ञायाम्। अकर्तरि इति सप्तम्यन्तं भवति, च इति अव्ययपदं भवति, कारके इति सप्तम्यन्तं भवति, संज्ञायाम् इति च सप्तम्यन्तं भवति। पादारूजपिषस्पृशो घञित्यनुवर्तते, धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र अनुवर्तन्ते। व्याख्याता कथयति कारके इति प्रत्ययार्थनिर्देशः न तु उपपदं। नाम प्रकृते यः प्रत्ययः विधास्यते सः अकर्तृर्थे कारके संज्ञायां गम्यमानायां विधास्यते इति भावः। अतः उपपदं तु नास्ति। कुतः? व्याख्यानात्। संज्ञाशब्देन रूढिर्विवक्षिता, नाम रूढ्या लब्धाः ये संज्ञाशब्दाः ते अत्र विवक्षिताः वर्तन्ते। तेन राग इति वक्ष्यमाणम् उदाहरणं सङ्गच्छते इति अग्रे वक्ष्यते। तदुदाहरणं मूले च उक्तं कर्तृभिन्ने कारके घञ् स्यात् इति।
अस्तु, अग्रे उदाहरणसिद्धिः भविष्यति। अस्य उदाहरणं वयं द्रक्ष्यामः। अन्यानि च अग्रिमं सूत्रं च अत्र वयं द्रक्ष्यामः, न लोपविधायकम्। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे तृतीय एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।